पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नधश्यो नो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपति पराधीनहृदये पवित्रीकर्तुं नः पशुपतिपराधीनहृदये पवित्रीकर्तुं नः पशुपतिपराधीनहृदये पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दया मित्रैर्नेत्रैः अरुणधवल श्याम रुचिभिः दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नदशोनो गङ्गा तपन तनयेति ध्रुवमयम् नदशोनो गङ्गा तपनतनयेति ध्रुवमयं नदशोनो गङ्गा तपनतनयेति ध्रुवमयं नदशो नो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नधश्यो नो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम्